धनोरघोरा पापकाश्री अया नस्तनुभासन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरत्रताङ्कुरमाहिगुंसे पुरुषं जगत शवेन वचसा त्वा गिरिसाच्चा वदामसि यथा नः सर्वमिज्जगत यष्मकं समनासत अध्यपूज दधिभक्तप्रथमो देव्योऽभिषक अहेगुस्त सर्वां जम्भयं सर्वाश्रयादधान्यः असव्यस्ताम्र अरुणोदमबृषमङ्गलः ये क्षेमाकं रुद्राभितो दक्षत्रदा सहस्र सो वैशाखं हेडयीमहे असव्यावसर्पधनीलग्रीवोऽविलोकितः उतैनं गोपा अदृशन्नदृशनधार्यः उतैनं विश्वाभूतानि सदृष्टमृयादनः नमस्तनीलग्रीवाय सहस्राक्षाय मेढुषे अधोजे अस्य सत्त्वानोकन्तेभ्यो करन्नमः प्रमुञ्च तन्वनस्नोपयोरात्रियोर्जां यासदेकशवपराता भगवोप अवदत्यधनस्तकुं सहस्राक्षा शते शते नशैर्यशल्यानामकाशिभवनश्रमणा भव वेज्जन्तनक्कपर्तिनवसल्योपाणवाकुं मुद अनेसन्नश्रेषवाभृतनशङ्गतिः या देहे धर्मेणुष्टमहस्ते बभूव देदनः अयास्मान् विश्वतस्मक्ष्मया परभुज नमस्ते स्वायुधाय अनाथाय दुष्टवे उपाभ्यामदते नमो बाहुभ्यां तमधन्वने परिदे धन्वनोकेतिरस्मान् पुनक्तविश्वतः अधोषिस्तवारे अस्मदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रियाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यभागवे नान्ये